विष्णोः परमं पदकं सदा पश्यन्ति सूरयः दिवि चक्षुरादतम् तद्विप्रासो विपन्यवो जाग्रभागुं सत्समिन्धते विष्णोर्यत्परमं पदं पर्याप्त्य अनन्तरायाय सर्वस्तोमोतिरात्र उत्तममहद्भवति सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेन आप्नोति सर्वं जयति। श्रीमङ्गलं स्तम्भडिम्बाय मङ्गलं मृत्युमृत्यवे मङ्गलं रौद्ररूपाय नरसिंहाय मङ्गलं हिरण्यकशिपुं हत्वा दैत्येन्द्रं देवकण्ठकं जगद्रक्षणधुर्याय जगद्बीजाय मङ्गलं प्रह्लादस्फुरिसन्तुष्टप्रसन्ननिजमूर्तये वरदाभयहस्ताय वरदाय मङ्गलम् आसाद्यनगरीं दिव्याम् अभिषिक्ताय सीतया राजाधिराजराजाय रामभद्राय मङ्गलम् परिमदाचार्यपुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम्। गोविन्दा।